श्रीलक्ष्मीसहस्रं वक्षस्थलावस्थानस्तबकः। श्रये शेषाचलमणेः शार्ङ्गिनो हृदयङ्गमाम् अनुकम्पामि वा कम्पाम् अम्बाम् अम्बुजवासिनीं। श्रये शेषाचलमणेः शार्ङ्गिनो हृदयङ्गमाम् अनुकम्पामि वा कम्पाम् अम्बाम् अम्बुजवासिनीं। कल्याणदिव्यकरुणादिगुणाम्बुराशे काङ्क्षादिकाप्युदयदायि कटाक्षलेशे भद्राय दैत्यजितुरकृतनित्यवासे भक्तिस्थिरेण मनसा भवतीम् उपासे। नालीकसम्भवभवादिसुराभिवन्द्ये नानाविधाकृतकवाङ्मयमौलिवेद्ये पाथोधिपुत्रिपदि वक्षसि नित्यहृद्ये भान्तिम् अनन्यशरणो भवतीं प्रपद्ये। शय्यागृहं तव पिता जगतां नियन्तुः भ्राता दृकेक इतरः पुनरङ्गभूषा। वक्षस्य मुष्य वरदे त्वमवस्थिता तत् वालभ्यमम्ब भवदीयमनन्यलभ्यम्। भ्रातुर्विधुर्वसु समृद्ध्य सखेषु पद्मेषु आस्ते रमेत्यपयशः प्रशमाय नूनम्। सोदर्यकौस्तुभशुभावहमब्धिकन्ये वक्षस्त्वमावससि वेङ्कटनायकस्य। भगवतः प्रदिको हृदिमास्मभूत् समुदयद्विजिनेषु जनेष्विति अवहिता जगदम्बहिताय नो हृदयमेव हरेरधितिष्ठसि। पनिशैलपतेः त्वमिन्दिरे भवसि प्राणसमेति साम्प्रतम् अमुना भवति यतः स्वयं हृदये प्राणपदे निवेशिता। उरगात्रिपतेरुरस्थलस्था कमले तद्गलशङ्खगर्भमुक्तैः शुचिहारमहः सुरस्वरन्ति सलिलैरम्ब सदाभिषिच्यसे त्वं। कुमारी क्षीराब्धेः कुसुमसुकुमाराङ्गी भवति नवं पद्मं सद्ममृदिमरमणीयं विजहति। शरण्ये त्रातुं नः शरकिनघणं कौस्तुभशिला कठोरं गाढोरः शयसि कृपया कैटभरिपोः। श्रीवत्साङ्कं चिरतरमुरः सीमगोष्ठं मुरारेः अध्यासीनाम् अनघ हरितोदारकान्त्याभिरामं। कल्याणि त्वां सुलभममृतं संश्रितानां दुःखानां श्रीराम्भोदेहे समुदितवतीं ब्रूमहे कामधेनुं। विश्वातीतो जयति वृजिनः ह्रासदेवासुदेवः पद्मे तस्याप्युपरि महिमा भासते तावकीनः। क्षेत्रज्ञानां हृदयमनिशं कञ्जनाभोदिशेते तस्यापि त्वं हृदि हृततमो राजसे राजसे यत्। वीक्षन्ते ये वेङ्कटक्ष्माभृदिन्दोः सूरस्थाने शोभमानाम् इह त्वां। दुग्धोदन्वत्पुत्रि दिव्यं पदं ते सूरस्थानं हन्त भित्त्वा विशन्ति। पलिवसुमुषप्रकर्षाद् उच्चोरस्थलमुपेत्य कमले त्वम् अस्माकम् अपतगानाम् अरसे चिरकालसञ्चितान् अर्थान्। शशिलेखा भवती च क्षीरब्धेः उद्गते तयोराद्या धारयति कृष्णमन्तः कृष्णेनान्तस्तु धार्यते चरमा। वनमालायाम् उषितां विश्वविभोर्भुजतमालविटपान्तः कामपि कनकलतां त्वां कलशाकूपारकन्यके मन्ये। परमतुलसीदमनघे वनमालाप्तं सुलक्ष्मणाकलितं
कलयसि सद्रूपयुतं कमले वक्षो हरेर्महारामं दृष्टात्मप्रतिबिम्बितेषु मनिषु द्रागिन्दिरेमास्मभूत् अन्धस्तेष्वबलान्तरस्थितिधिया कोपस्तवेत्यच्युतः शङ्कोन्मेषकथापथातिपतितं सन्त्यक्तरत्नान्तरः तं त्वत्सोदरमेव कौस्तुभमणिं दत्ते भुजाप्यन्तरे सस्नेहपूर्तिदुदितत्रिदशोपसेवः दीप्तो हरेरुरसि देवि तवेष्टगेहे अस्माकम् आन्तरतमः प्रशमय्य मुक्तेः मार्गं प्रकाशयतु कौस्तुभरत्नदीपः सरसिजनिलयापि वैभवेन स्फुरसि निरेणसि मानसे मुनीनां उरसि मुररिपोरुपोढहारे शिरसि च देवि गिरां पुरातनीनां शुभश्रीवत्साङ्गं शुचिरुचिरहारं मुररिपोः तमालाभं वक्षस्तरलवनमालासुरभिलं परिष्कुर्वाणां त्वां भवजलधिशोषाय कलये जगन्मातः प्रातस्तनजलजदायादवदनां प्राचीनवाक्परिषदां परतत्त्वचिन्तां व्यालेन्द्रभूधरपतिर्व्यपनेतु कामः कान्तो बिभर्ति भवतीं कलशाब्दिकन्ये भूषा विशेषमिव देवि भुजान्तराले स्वभावादुन्मीलद् वकुलसुमनः कोमलतनोः तव क्लेशाशङ्काकुलितहृदयेनापि हरिणा त्वदाक्रान्ते हन्त युधसितुमुरस्यम्बपुलकाः न शक्यं ते पद्मे न खलु सुलभः कण्टकजयः निरत्ययं नीलमहो निधानं कान्तं मुकुन्दाभिदम् इन्दिरे त्वं निरञ्जनैरेव जनैर्गृहीतं वीक्ष्य स्थिता वक्षसि रक्षितुं किं जननि पुष्यसि तामरसम्पदं वितनुषे च न तामरसम्पदं परमुरस्फुरणप्रतिरोधिनं परमुरस्फुरणं नयसेद्भुतं यदि नाम विष्णुभक्षः क्षणमत्यक्षः क्षमामयि रमे त्वम् आगस्विनस्तदानो नैवारक्षिष्यदूष्मलो नाथः हृदये कमलदलाक्षी त्वत्पदलाक्षीय लक्ष्म भवतीं च दददूष्मलोऽपि कृष्णः अप्यधिकारुण्यं वहत्यहि गिरीशः इति श्रीमद्वेङ्कटाद्वरिविरचिते श्रीलक्ष्मीसहस्रे वक्षस्थलावस्थानस्तबकः तृतीयः।